नमस्सर्वेभ्यः। अद्य दशगणीवर्गस्य 12 पाठः। अद्य वयं लिट्लकारस्य शिष्टानां धातूनां रूपाणि प्रक्रिया कथं भवति इति जानीमः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। लिट्लकारे इमे प्रत्ययाः परस्मैपदानां नलतुसु स्थलथुस णल्वमाः इति आदेशाः आत्मनेपदे लिटस्तझयोरेशिरेच्, अन्येषां टितात्मनेपदानां टेरे थासस्से इत्येतैः सूत्रैः प्रत्ययाः निष्पाद्यन्ते। प्रक्रियादृष्ट्या धातूनां वर्गत्रयम् अस्माभिः दृष्टं। प्रथमवर्गे ये धातवः सन्ति तेषां सर्वेषां रूपाणि कथं भवन्ति इति गतवर्गे ज्ञातवन्तः। द्वितीयवर्गे तन् सन् इति धातुद्वयं, तृतीयवर्गे पञ्चधातवः एध् हु भी चुर् चिन्त् एते धातवः अवशिष्टाः सन्ति। एतेषां रूपाणि ज्ञातुम् अद्य प्रयत्नं कुर्मः। तत्र लिट्लकारे यदा वयं प्रक्रियां चिन्तयामः तत्र अंशत्रयं भवति। प्रथमतः धातौ यत् परिवर्तनं साक्षात् धातोः आदेशः अथवा द्वित्वम् अभ्यासकार्याणि इति। ततः प्रत्ययस्य कार्याणि प्रत्ययादेशाः इडागमः इत्यादि। तदनन्तरम् अङ्गकार्यं धातु प्रत्ययानां योजने यद्यत् कार्यं भवति तत्। तत्र शीघ्रं पश्यामः। सो द्वित्वं लिटिधातोरनभ्यासस्य इति सूत्रेण द्वित्वं सर्वेषां धातूनां विधीयते। द्वित्वे कृते अभ्यासस्य ह्रस्वः आदेः हलः शेषः अन्येषां हलां लोपः कवर्ग हकाराणां चवर्गादेशः महाप्राणानाम् अल्पप्राणादेशः भूधातोः अकारादेशः अभ्यासस्य आदौ विद्यमानस्य अकारस्य दीर्घः अभ्यासात् परस्य हन्तेः हकारस्य कुत्वम्। सो एतानि सर्वाणि धातौ परिवर्तनानि भवन्ति। द्वित्वे कृते अभ्यासम् आश्रित्य भवन्ति। द्वित्वात् पूर्वमेव लिट्यन्यतरस्याम् इति सूत्रेण अद् धातोः विकल्पेन घस् इति आदेशः भवति। अतः तत्र रूपद्वयं भवति। प्रत्यये प्रत्ययादेशाः दृष्टाः। आर्धधातुकस्य ड्वलादेः लिट्लकारस्य लिट् च इत्यनेन आर्धधातुकत्वं विधीयते। तत्र वलादिप्रत्ययानाम् इडागमे प्राप्ते कृसृ भृवृ स्तुद्रुसृषुवो लिटि इति सूत्रेण एतान् अष्टौ धातून् विहाय अन्येषां लिट्लकारे इडागमः न भवति इति नियम्यते। इदं नियमसूत्रम्। अर्थात् लिट्लकारे इडागमस्य प्रतिषेधः भवति चेत् एतेषामेव धातूनां भवति। So all dhatus whether they are set, wait or anit, so they are mass converted into set by this. Okay. Tatah thal pratyayasya vishishya सूत्रद्वयम् अस्ति। धातुः अजन्तः अनिट् मूलतः अनिट् अजन्तः अथवा मूलतः अनिट् ह्रस्व अकारवान् अस्ति चेत् थलि इडागमः प्रतिषिध्यते इति सूत्रद्वयेन उच्यते। ऋतो भारद्वाजस्य इत्यनेन तु भारद्वाजस्य मते ऋदन्तादेव धातोः थलः इडागमनिषेधः इति उच्यते। अतः अत्र सङ्ग्रहः कारिकया दीयते। कारिका स्मर्यते चेत् वस्तुतः इदं सम्यक् स्मर्तुं शक्यते। अजन्तः अकारवान् वा यः तासि अनिट् थलि वेडयम्। अजन्तः अथवा अकारवान् धातुः तासि अनिट् अस्ति चेत् थलि वेट् भवति। ऋदन्त ईदृक् नित्य अनिट्। सो ईदृक् इत्युक्ते तासौ अनिट् यः धातुः सः ऋकारान्तः अस्ति चेत् थलि नित्यम् अनिट् भवति। क्राद्यन्यः लिटि सेड् भवेत्। सो अन्येषु लिट् प्रत्ययेषु
क्रादिभिन्नाः सर्वे धातवः सेटः भवन्ति इति संग्रहकारिका। एतेषां सर्वेषाम् अपवादेन इडत्यर्थिव्ययतीनाम् इत्यनेन अधधातोः पुनः वस्तुतः उपदेशयत्वतः ऋतो भारद्वाजस्य इत्यनेन विकल्पेन इडागमे प्राप्ते नित्यम् इडागमः पुनः विधीयते। सो एतत् सर्वमपि प्रत्ययस्य विषये स्मर्तव्यम्। तदनन्तरम् अङ्गकार्याणि कानि भवन्ति? भूधातोः अजादौ प्रत्यये परे वुगागमः भवति। सामान्यतः नल् प्रत्यये अचोइणिति इत्यनेन अथवा अत उपधायाः इत्यनेन वृद्धिः। तद्भिन्ने पित् प्रत्यये सार्वधातुक अर्धधातुकयोः अथवा पुगन्तलघुपदस्य च इत्यनेन गुणः। सो पुगन्तलघुपदस्य च इति तु त्रिषु अपि भवति, तिप् सिप् मिप् इति। सार्वधातुक अर्धधातुकयोः इति तु थलि भवति अथवा नलः यत्र नलुत्तमो वा इत्यनेन नित्वं विकल्प्यते। नित्वं नास्ति चेत् सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः भवति। वृद्धिपक्षे एकं रूपं, गुणपक्षे अपरं रूपम् इति भवति। असंयोगात् लिट् कित् अपित् प्रत्ययः, लिट्लकारस्य अपित् प्रत्ययाः असंयोगात् पराः सन्ति चेत्, अर्थात् अङ्गं संयोगान्तं नास्ति चेत् तस्मात् परतः ये लिट्लकारस्य प्रत्ययाः तेषां कित्वम् अतिदिश्यते। अतः तत्र गुणः न भवति, गुणनिषेधः भवति। गुणनिषेधे कृते सूत्रद्वयस्य प्रवृत्तिः सम्भवति। धातुः असंयोगपूर्वः इकारान्तः अस्ति चेत् एरनेकाचो असंयोगपूर्वस्य इत्यनेन यण् भवति। संयोगपूर्वः इकारान्तः अथवा उकारान्तः अस्ति चेत् अचिष्णुधातुभ्रुवां युवोर्यङ् वङौ इति इयङ् उवङ् आदेशौ भवतः। गम हन जन खन घसां लोपः किङित्यनङि किति प्रत्यये, अर्थात् अपिति प्रत्यये एतेषां धातूनाम् उपधायाः लोपः भवति। जघ्नतुः, जक्षतुः, जग्मतुः इत्यादिषु दृष्टम्। Any questions? Were you able to work out the dhatus given in last class? KP prashnaah santi va? I have one Sanya Bhagini. It's not there that pratyaya karyani step had to be included. Is it for fate or is it for and it should be necessarily included in there as a mandatory step? Your voice is breaking. I did not get the question at all. Oh, okay. Let me try once again, otherwise I can write it out for you. Yeah. I said that during the the prakriya, this Seth and Amit check as per the flow chart. When we write, how do we actually show the prakriya? When showing in prakriya, in the step where we write the idagama, there only we have to mention. Say for example, if it is for say avet dhatu, say kri dhatu, and we take it as thal pratyaya, kri plus tha. So where we are adding the idagama is by ardha dhatukasya dvaladehe, but there before or after or along with that we have to write a note saying, say mentioning the sutras. Say for example, for hanadhatu it will be like achastasvatha उपदेशे अत्वतः ऋतो भारद्वाजस्य इति नियमेन थलि विकल्पेन इडागमः भवति. So that note which I had showed, I think in last class, the PPT had, that one will have to be written along with the ardhadhatukasya dvaladehe wherever you are doing idagama. If we are not doing idagama, then again we can either mention it as a step. There are very few dhatus for which we don't do, only these. So not this one. There was one more slide, right? Was it last class or the class before that? I think I did write that. Okay. For instance, let's take the example of Han. Right? So in Han, when we come to like
and then Jagannatha. When you are writing the va Jagannatha, you can always write it within the bracket that Idagama Vikalpena Bhavati. अतः इदागमः विकल्पेन भवति क्रिया आर्धधातुकस्य भवामि. Yeah. Okay. So this note, so whatever is there in this slide, so this note you will have to write along with ardhadhatukasya idvaladehe. This note Kradiniyama Idagamaha is not exact sutra, right? It's okay, it's an accepted thing. Kradiniyama is this sutra. So you can either write the sutra and say iti idagamaha, but Kradiniyamad idagamaha is a very much accepted statement in Vyakarana, because the sutra itself doesn't say anything about the other dhatus. It just mentions these dhatus, and it is a niyama sutra. So to specify that, because of that niyama, we always say Kradiniyamad idagama. So Kradiniyama is one of the standard terms which is always used. Most of the So if you want, was around this. That's why I asked. yeah. So you can also mention the sutra itself. That is also fine, not an issue. So either you can say Krisru Brabras Sudrusru Shuvoliti iti niyamat idagama nishedhaha or idagamaha, or just Kradiniyamad idagamaha. Both of them will be accepted. I mean, it's understood basically within the Vyakarana. Any other questions? No? No questions. Does it mean everything is clear, or does it mean nothing is clear? Shaktamba, were you all able to work out the forms at least? I mean, to an extent, not maybe from memory right now, but The biggest issue is we don't know the forms. yeah, that is true. I mean, as we go in Vyakarana for Prakriya, knowing forms is a huge advantage. Like if you know the forms, you will, I mean, what to do to get there almost becomes obvious once we study a bit. Like you see Juhotha, I mean, by now you could just say, okay, there is a guna or the avadesha, ayadesha and so on. But also as we keep working out, it will work both ways, as in the more, if we write Prakriya more, we become more familiar with the pattern and we can remember the forms. And once we remember the forms, the Prakriya writing also becomes easy. Okay, but tattu asti abhyasaha kartavyaha eva, because especially Prakriya, no amount of listening to a class will help you. What you write and practice or do a oral drill, tadekameva tatra upayogaya bhavati. Atah kurvanti iti vishwasya agre gacchamaha. The second type is tan and san. Asmakam asmabhihi adhiyamaneshu dhatushu द्वौ एव धातु, तथापि अयं नियमः बहूनां सामान्य धातूनां भवति. यथा पठ धातुः, पच धातुः, बहूनां भवति. नियमं पश्यामः, ज्ञायते. सो तेषां किं भवति? ततन्, द्वित्वे कृते अङ्गं तु ततन्, तन् तन् हलादिशेषः ततन्, एवं ससन् इति अस्ति. पित्सु प्रत्ययेषु अर्थात् नलि अत उपधायाः इति वृद्धिः भवति. सो ततान, ततान, ततन इति उत्तमपुरुषे एकवचने रूपम्. अपित्सु प्रत्ययेषु विशेषः अस्ति. बहु मुख्यम् इदं सूत्रम्. अत एकहल् मध्ये अनादेशादेः लिटि इति सूत्रम्. Very important to understand it clearly, because there are multiple conditions for it to operate. किमुच्यते? अत एकहल् मध्ये अनादेशादेः लिटि एत् इति अनुवर्तते, किङ् इति इत्यपि अनुवर्तते. किं दीयते? अतः नाम ह्रस्व अकारस्य, एत् एकारादेशः भवति इति एकः भागः. अकारस्य एकारादेशः. So if we go directly to the sutra, we can see the anuvrittis better. So अकारस्य एकारादेशः अपि च लोपः. So अत्र लोपो अभ्यासस्य इत्यनेन, so घसोरेद्धाव अभ्यासलोपश्च इत्यनेन अभ्यासस्य लोपः विधीयते.
सो अनेन सूत्रेण कार्यद्वयं विधीयते. किं किं कार्यं? सॉरी, अभ्यासस्य लोपः, अकारस्य एकारादेशः. सो तन् इत्यत्र त इति अभ्यासः, द्वित्वे कृते पूर्वः अभ्यासः. सो त इति यः अंशः तस्य लोपः, तन् इत्यत्र यः अकारः तस्य एकारादेशः. सो तन् becomes तेन, ससन becomes सेन, पपठ पेठ, पपच पेच. सो अभ्यासस्य लोपः, धातोः अत्र यः प्रत्ययात् पूर्वः अव्यवहितः अकारः तस्य एकारादेशः भवति इति कार्यद्वयम् अनेन सूत्रेण विधीयते. कदा भवति? प्रथमम् अस्ति किङिति इति अनुवृत्तिः, लिट् लकारे किति प्रत्यये परे. असंयोगात् लिट् कित् इत्यनेन अपित् प्रत्ययः, संयोगान्तं नास्ति अङ्गं चेत् अपित् प्रत्ययः किद्वत् भवति. अतः अतुः नल् इत्यत्र न भवति, अतुस् उस् अपित्सु प्रत्ययेषु भवति. सो ततन् अतुः इत्यत्र कित् प्रत्ययः अस्ति, अतः त इत्यस्य अभ्यासस्य लोपः, तन् इत्यत्र अकारस्य एकारः, तेनतुः, ततान तेनतुः तेनुः, पपाठ पेठतुः पेठुः, पपाच पेचतुः पेचुः इति भवति. अन्यत् किम् अपेक्ष्यते? अत्र एकहल् मध्ये अत्, सः अकारः. सो यस्य अकारस्य एकारादेशः कर्तुम् इष्यते सः एकहल् मध्ये भवेत्. एकहल् मध्ये इत्युक्ते किम्? पूर्वम् एकः हल्, परम् एकः हल्, हल् द्वयं न भवेत् इत्युक्ते संयोगः न भवेत् इत्यर्थः. यथा ववन्द् इत्यस्ति चेत् किमस्ति? तत्रापि अकारः अस्ति, right? So if for example, so ववन्द् इति स्वीकुर्मः, तत्र किमस्ति? व व अ न द, right? So अत्रापि अकारः अस्ति, किन्तु परत्र हल् द्वयम् अस्ति. So this is not एकहल् मध्ये, पूर्वं परं च एकः एव हल् भवेत्. शश्रम इत्यस्ति, श्रम धातुः, तत्र द्वित्वे कृते श इति अभ्यासः. सो अनन्तरं किमस्ति? श ऋ अ म, अत्रापि अकारः अस्ति, किन्तु पूर्वत्र हल् द्वयम् अस्ति, एकहल् मध्ये नास्ति. सो एकहल् मध्ये इत्युक्ते अकारात् पूर्वम् एकः एव हल्, परम् अपि एकः एव हल्. A single consonant, an akara which is flanked by a single consonant before and after. Tadrishaha akaraha bhavet iti niyamaha. So all these you can see, papach, papath, sarvatra tadasti. Ataha kit pratyayah bhavet, akaraha ekahal madhye bhavet iti niyamadvayam jatam. तृतीयः अपि नियमः अस्ति अनादेशादेः. अनादेशादिः, अनादेशः आदिः यस्य सः, न आदेशः अनादेशः, अनादेशः आदिः यस्य सः, यस्य अङ्गस्य आदिवर्णस्य, the first letter of the anga has not had an adesha because of lit ityarthah. Angasya prathamasya varnasya kopi adeshah nasti. Yatha tatan kimasti? Takarah, moola dhatau eva takarah asti. Papath, tatrapi moola dhatau eva pakarah asti. Kutra na bhavati tarhi anadeshadihi ityukte तदपि बहु प्रसिद्धं. यथा जगम इत्यस्ति, गम धातुः, तस्य द्वित्वे कृते किं भवति? जगम इति भवति. अत्र एकहल् मध्ये अस्ति,
गकार मकारयोः मध्ये अकारः, किन्तु अङ्गम् अङ्गस्य आदिवर्णः जकारः। जकारः कथम् उत्पन्नः? गम गम ग गम कुहोश्चुः इत्यनेन गकारस्य आदेशः जकारः। आदेशादिः एषः प्रथमः वर्णः आदेशेन प्राप्तः। So similarly, if you take say Jaghan or any such cases, so tatra adeshah bhavati prathamavarnasya abhyasakaryam vayam janimah abhyasatvena प्रथमवर्णस्य अभ्यासकार्यरूपेण कोऽपि आदेशः यत्र नास्ति सः इत्यर्थः। अनादेशादिः अङ्गस्य आदिमवर्णस्य, सः आदिमवर्णः मूलतः धातौ एव भवेत्, तत्र लिङ् निमित्तकः आदेशः न भवेत्। तत्र इतोपि विशेषः अस्ति, केवलम् आदेशः न भवेत् इति नोच्यते, लिङ् निमित्तकः आदेशः न भवेत्। किमर्थम्? So can you think of why this could be? The answer is actually on the screen. किञ्चित् विचिन्त्यते चेत् ज्ञायते। लिण् निमित्तकः नाम लिट्लकारस्य निमित्तेन आदेशः न भवेत्। द्वित्वं कृत्वा यत्र आदेशं कुर्मः अभ्यासस्य, सः सर्वोऽपि आदेशः लिण् निमित्तकः आदेशः, तद्भिन्नः आदेशः। तत्र सन् धातुः अस्ति, मूलधातुः कः? षण धातुः किल। सो षण इति मूलधातुः, धात्वादेशः सः इत्यनेन सकारः निष्पन्नः। एषः आदेशः, षकारस्य सकारः आदेशः एव, किन्तु एषः आदेशः अनैमित्तिकः आदेशः। धात्वादेशः सः इत्यस्य किमपि निमित्तं नापेक्ष्यते, अनैमित्तिकः सः आदेशः। तस्य भवति, अस्य सूत्रस्य प्रवृत्तिः भवति. This is still considered as anadeshadi because the adesha we are talking here is the adesha which is applying because of litlakara. यथा जगम जघन इत्यादिषु लिट्लकार निमित्तेन आदेशः भवति, तत्र अस्य सूत्रस्य प्रवृत्तिः न भवति. But if you do धात्वादेशः सः or नोनः, for example nam dhatu, nam nanam nanama nematuhu nemuhu, so you have nanam, tatra sarvamapi asti, so kit pratyayah bhavati, nanam atuhu, so ekahal madhye akarah asti. अत्रापि एषः आदेशः नोनः इत्यनेन कृतः आदेशः लिण् निमित्तकः आदेशः न। अतः एतादृशेषु सूत्रस्य प्रवृत्तिः भवति। जगम अनन्तरं जघन इत्यादिषु न भवति। स्पष्टं सूत्रार्थः अवगतः? So there are three conditions. First is pratyaya should be kit, अर्थात पित्सु प्रत्ययेषु न भवति। द्वितीयम् अकारः एकहल् मध्ये भवेत्, अकारात् पूर्वं परञ्च एकः एव हल् भवेत्, द्वितीयः हल् न भवेत्। अनन्तरम् अनादेशादिः अङ्गस्य आदौ यः वर्णः अस्ति सः लिण् निमित्तक आदेशरूपः न भवेत्। एवं नियमत्रयम् अपि अस्ति चेत् किं भवति? अभ्यासस्य लोपः, अकारस्य एकारादेशश्च भवति। ज्ञातं? सो ततान तेन तुः तेनुः, तेन थुः तेन, तेनिव तेनिम। आत्मनेपदे तु सर्वत्र भवति। तेने तेनाते तेनिरे, तेनिषे तेनाथे तेनिध्वे, तेने तेनिवहे तेनिमहे। किमर्थं? तत्र सर्वे प्रत्ययाः कित् प्रत्ययाः, अतः सर्वेषु प्रत्ययेषु भवति। अपरमेकं सूत्रमस्ति, अत एकहल् मध्ये अनादेशादेः लिटि थलि च सेटि, समानं सर्वम् अनुवर्तते। सेट् थल् प्रत्ययः, थल् प्रत्ययस्य यत्र इडागमः अस्ति तत्रापि समानं भवति। किम्?
इट् सहिते थल् प्रत्यये अपि पूर्वोक्तरीत्या अभ्यासलोपः अकारस्य एकारादेशश्च भवति. Very simple. If you understand that, this is very easy. Thali cha seti. Yatha tan san ubhau api dhatu set. They are originally set. So tatan itha. So thalaha idagamaha kriyate. Tataha tatan itha tenitha. So akata ityasya lopaha akarasya ekaraha tenitha. ससन इथ सेनिथ. रूपाणि पश्यामः चेत् नल् प्रत्यये अत उपधायाः इति वृद्धिः, थल् प्रत्यये थलि च सेटि इत्यनेन, अन्येषु अपित्सु प्रत्ययेषु अत एकहल् मध्ये अनादेशादेर्लिटि इत्यनेन अभ्यासलोपः अकारस्य एकारः. सो ततान तेनतुः तेनुः, तेनिथ तेनथुः तेन, ततान ततन, नलुत्तमो वा यत्र नित्वमस्ति तत्र अत उपधायाः इति वृद्धिः, तदभावे केवलं ततन, ततान ततन, तेनिव तेनिम. आत्मनेपदे तु सर्वत्र अत एकहल् मध्ये अनादेशादेर्लिटि इति एत्वं भवति. तेने तेनाते तेनिरे, तेनिशे तेनाथे तेनिद्वे, तेने तेनिवहे तेनिमहे. समानं सन इत्यस्य कोऽपि भेदः नास्ति. ओके. कृपया लिन् निमित्तक आदेशम् इतोपि विवरणं ददाति चेत्. यत्र तत्र प्रथमवर्णस्य आदेशः यत्र भवति तत्र द्वेधा आदेशः भवितुम् अर्हति किल. यथा इदानीं धातुद्वयं स्वीकुर्मः. यथा गम धातुः अस्ति. गम धातुः तस्मात् लिट्लकारः, तत्र लिटि धातोरनभ्यासस्य इत्यनेन द्वित्वं भवति. हलादिशेषः इत्यनेन अभ्यासस्य तत्र आदिः हल् शिष्यते, अन्येषां हलां लोपः भवति. इदानीं कुहोश्चुः इत्यनेन तस्य गकारस्य जकारादेशः भवति, जगम इत्यस्ति. अत्र सः जकारः, अभ्यासस्य आदिमवर्णः जकारः आदेशेन निष्पन्नः. कः आदेशः? कुहोश्चुः इत्यनेन छुत्वं भवति. कुहोश्चुः इति कदा भवति? अभ्यासस्य भवति. अभ्यासः कदा भवति? पूर्वः अभ्यासः, द्वित्वे कृते अभ्यासः. द्वित्वं कथं भवति? लिटं निमित्तीकृत्य भवति. एवं परम्परया सम्बन्धः. So the dvitva is because of lit. Only when we have dvitva you get this adesha which is kuhoshchuh. Whereas for shan dhatu tatra adaveva king kurmah dhatvadesha saha ityanena sakaram kurmah. Atra sakaraha adeshah kintu tatra lit napekshyate. Sanati ityatra क्षम्यतां सनोति इत्यत्र लट्लकारे अपि भवति. सर्वत्र यतोहि धात्वादेशसः इति अनैमित्तिकं कार्यं, तत्र लिटम् आश्रित्य तत् कार्यं नास्ति. right? So here sakarah adeshah kintu lin nimittakah na. It is not dependent on lit lakara. So atra san iti dvitve krite haladisheshah sasan iti krite atra अनादेशादेः इति उक्ते अपि अत्र तत्कार्यं प्रवर्तते. सेनतुः सेनुः इति भवति, किन्तु जगम इत्यत्र न भवति. जगाम इत्यत्र गेमतुः इति न भवति. It could, you can also take other dhatus. धन्यवादः. अग्रे गच्छामः. अस्माकं तृतीयः वर्गः. तत्र एध् हु भी चुर् चिन्त् इति धातु पञ्चकम् अस्ति. एतेषां रूपाणि ज्ञातुं तत्र आम् इति कश्चित् प्रत्ययः अस्ति. तत्सम्बद्धानि सूत्राणि ज्ञातव्यानि. सो आम् इति प्रत्ययः. कास् प्रत्ययात् आम् अमन्त्रे लिटि इति सूत्रं. सो दिस् इस् द फस्ट् सूत्र विच गिव्स् आम्. वस्तुतः तत्र इट् इस् अ स्माल् प्रकरण.
just after the sanadi pratyayas. So sanadyanta dhatavah ends here 32. So syatasi lilatoho sip iti dattva kas pratyayad am amantre liti. So from 35 till 39 पंचभिः सूत्रैः आम इति प्रत्ययः विधीयते. कृञ्चानुप्रयुज्यते लिटि इत्यनेन तेषाम् अनुप्रयोगः अपि विधीयते. So these 6 are sutras which are to be known. तत्र वयम् अत्र सूत्रद्वयं त्यजामः यतोहि दयायासश्च इति सूत्रं विशिष्य तेभ्यः धातुभ्यः एव उष विद जागृ. So these are for specific dhatus which we are not studying. So kas pratyaya damumantre liti ijadescha gurumato nrichah bhi hri bhr huvam shluvaccha. So bhi and hu are here. Kas pratyaya damumantre liti ijadescha gurumato nrichah iti sutratrayam asmabhihi jnatavyam. Kimuchyate? कास् इति त्यजामः. कास् इति विशिष्टः धातुः. कास्र शब्दकुत्सायाम् इति धातुः. प्रत्ययात् आम भवति. लिट्लकारे परे प्रत्ययात् इत्युक्ते धातोः विशेषणं. धातोः इति अनुवर्तते. प्रत्ययात् इति धातोः विशेषणं येन विधिस्तदन्तस्य इत्यनेन प्रत्ययान्त धातुभ्यः. सो प्रत्ययान्त धातुभ्यः लिट्लकारे परे आम प्रत्ययः भवति इति सूत्रार्थः. प्रत्ययान्त धातवः इत्युक्ते के? सनाद्यन्ता धातवः इत्यनेन येषां धातुसंज्ञा विधीयते ते प्रत्ययान्त धातवः. मूल धातुपाठे उपदिष्टाः औपदेशिक धातवः. एते सनादयः 12 प्रत्ययाः सन्ति. तदन्तानां सनाद्यन्ता धातवः इत्यनेन धातुसंज्ञा विधीयते. एते आतिदेशिक धातवः अथवा प्रत्ययान्त धातवः इत्युच्यन्ते. सो सनाद्यन्तेभ्यः लिट् लकारे परे आम प्रत्ययः भवति. यथा चोरी इति निजन्तः धातुः अस्ति. चुरु धातुः सत्यापपाश रूप वीणातूल श्लोक सेना लोमत्वच वर्म वर्ण चूर्ण चुरादिभ्यो णिच् इत्यनेन अनैमित्तिकतया तत्र णिच् प्रत्ययः क्रियते. चोरी इत्यस्य सनाद्यन्ता धातवः इत्यनेन धातु संज्ञा. एषः प्रत्ययान्त धातुः. लिट् लकारे परे धातोः आम इति प्रत्ययः भवति. So this is like a vikarana pratyaya. Right? यथा स्यतासि लिलटोः इत्यादि विकरण प्रत्ययाः सन्ति. एवं आम इत्यपि विकरण प्रत्यय सदृशः. It is also given in the series of vikarana pratyayas. किन्तु विशेषः अस्ति अत्र. एवं लिट्लकारे परे प्रत्ययान्त धातुभ्यः आम इति प्रत्ययः भवति. स्वयं प्रत्ययः. आम is also a pratyaya. It is within the pratyayadhikara. एवं सन्नन्त चिन्ति इत्यपि निजन्तः धातुः. लिट् लकारे चिन्ति आम लिट्. अन्ये सन्नन्तः धातुः अस्ति चेत् चिकीर्ष कर्तुम् इच्छति इत्यर्थे कृ धातोः सन् प्रत्यये चिकीर्ष इति सन्नन्तः धातुः. तस्मादपि लिट् लकारे परे. Sorry. So this should be plus lit. So लिट् लकारे परे आम इति विकरण प्रत्ययः मध्ये भवति. सो चिकीर्ष आम लिट्. प्रत्ययान्त धातुभ्यः लिट् लकारे परे आम प्रत्ययः भवति. सूत्रं कास् प्रत्ययात् आम अमन्त्रे लिटि. द्वितीयं सूत्रमस्ति इजादेश्च गुरुमतः अनृच्छः. सो प्रत्ययान्तः नास्ति. औपदेशिकः धातुः. सः कीदृशः भवेत्? इजादिः. इच् इति प्रत्याहारः. अच् प्रत्याहारे अकारं निष्कासयामः चेत् इच् इति प्रत्याहारः भवति. So इच् is any vowel other than akara. So if it is starting with a swara other than akara and guruman. Guru इत्युक्ते किम्? दीर्घञ्च संयोगे गुरु दीर्घञ्च इति सूत्रद्वयेन गुरुसंज्ञा विधीयते. ह्रस्वस्वरः
अग्रे संयोगः अस्ति चेत् गुरुसंज्ञकः भवति, दीर्घस्वरः अपि गुरुसंज्ञकः भवति. So it should either be a दीर्घ ich letter or a hrasva ich letter followed by a संयोग. तादृशः धातुः अस्ति चेत् तस्मात् लिट्लकारे परे आम् इति प्रत्ययः भवति. किमुदाहरणम्? एध् एकारः इच् वर्णः दीर्घः, so it is guru. So एध् इत्यस्मात् लिट्लकारे एध् आम् लिट् इति भवति. अन्यत् पश्यामः. इन्व इति धातुः अस्ति. इवि धातुः, तत्र इदितोनुं धातोः इत्यनेन नुमागमः भवति. इन्व अयम् इजादिः, ह्रस्वस्वरः किन्तु अग्रे संयोगः अस्ति, अतः इकारः गुरु. अतः इन्व लिट् इति स्थिते इन्व आम् लिट्. So the dhatu should start with an ich letter and contain a guru letter, right? So तादृशः अस्ति चेत् लिट्लकारे आम् प्रत्ययः भवति. अनृच्छः, other than ऋच्छ धातु, ऋच्छ धातुः अपि इजादिः गुरुमान्, किन्तु तस्य न भवति, अन्येषां धातूनां भवति इति द्वितीयं सूत्रम्. This is the second sutra which gives am. The first one is kas pratyayad amamantreliti, which is applicable for pratyayanta dhatus, especially for all 10th gana, because the 10th gana is completely nijantas. So all 10th gana dhatus will get am by kas pratyayad amamantreliti. In other ganas, if it is irjadi and guruman, then you will get this. There are many dhatus, say iksh, ikshamasa, and so on. Okay. So this is the second sutra for am pratyaya. Tritiyam sutram asti bhi hri bhr huvam shluvaccha. Chatvarah dhatavah atra uchyante bhi hri bhr hu. सर्वेपि तृतीय गणस्य धातवः, जुहोत्यादि गणस्य धातवः. निभि भये ह्री लज्जायां, निभि भये बिभेति, ह्री लज्जायां जिह्रेति, डुभृन्य धारण पोषणयोः बिभर्ति, हु दान अदनयोः जुहोति. So these four dhatus, एतेभ्यः धातुभ्यः लीटि परतः आम् प्रत्ययः विकल्पेन भवति. Right? So if we look at the series there, so usha vida jagribhyah anyatarasyam iti vikalpah arabhyate. So agrima sutre api anyatarasyam iti anuvartate. Atah vikalpena am pratyayah bhavati. Shluvatcha, shlau iva karyam bhavati. Loto langvat atideshah, yatha langlakare tatha karyam. Atra tu yatha shlau. श्लौ किं भवति? श्लौ इत्यनेन द्वित्वं भवति, अभ्यासकार्याणि भवन्ति. सार्वधातुकलकारेषु पठितं. जुहोत्यादिभ्यः श्लुः इत्यनेन शपः श्लु भवति. श्लौ इति द्वित्वम्, अभ्यासकार्याणि अत्रापि भवन्ति इत्यर्थः. सो भी ह्री भृहुवाम् आम् प्रत्ययः विकल्पेन भवति. श्लौ इव कार्यं भवति. So श्लौ इव इत्युक्ते द्वित्वम् अभ्यासकार्याणि भवन्ति इत्यर्थः. किं भवति इति अग्रे पश्यामः. So basically who lit becomes who am lit. So bhi lit, bhi am lit. Am pratyayah bhavati. द्वित्वादिकम् अग्रे कुर्मः. एवं सूत्रत्रयेण आम् प्रत्ययः भवति. So among our dhatus it is 5. So edha dhatu gets am by ijadescha gurumato nrichha. For bhi and hu we get by bhi hri bhruvam shluvacha. And for chori and chinti we get by kas pratyayad amamantre liti. So once they get am, the rest is similar. Okay, am pratyaya vidhanam भिन्नैः सूत्रैः भवति, किन्तु तदनन्तरं कार्याणि समानतया भवन्ति पञ्चानामपि धातूनाम्. किं किं भवति अग्रे?
एषः आम् इति प्रत्ययः सः आर्धधातुकः अस्ति because it is not thing or shit, it is an आर्धधातुक अजादि प्रत्यय अतः अंगकार्याणि भवन्ति. कथं? you have चोरी आम् सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः भवति. चोरे आम् एचो अयवायावः चोरयाम्. so चिन्ति आम् गुणः चिन्ते आम् चिन्तयाम्. एध आम् becomes एधाम् तत्र किमपि कार्यं नास्ति. हु आम् तत्र किमुक्तं? श्लुवत्. श्लुवत् इत्युक्ते श्लौ इति द्वित्वं भवति. सो हु आम्. कुहोश्चुः इत्यनेन हु इत्यस्य झु. सो झु हु आम्. अत्र झुः इति उकारान्तं. सो सार्वधातुक अर्धधातुकयोः इति गुणः. झु हो आम् एचो अयवायावः झुहवाम्. अभ्यासे चर्चा जुहवाम्. सो हु इत्यस्य द्वित्वम् अभ्यासकार्याणि अपि भवन्ति. गुणः अवादेशः अपि भवति. सो जुहु आम् जुहो आम् जुहवाम्. समानं भी धातुः श्लौ इति द्वित्वं. सो भी आम्. अत्र सूत्रद्वयमपि लेखनीयं. श्लुवच्च इति पूर्वमेव उक्तं. श्लुवत् अतिदेशात् श्लौ इति द्वित्वं. ह्रस्वः भी आम् सार्वधातुक अर्धधातुकयोः इति गुणः. भीभे आम् एचो अयवायावः बिभयाम्. अभ्यासे चर्चा बिभयाम्. सो चोरयाम् चिन्तयाम् एधाम् जुहवाम् बिभयाम् इत्यस्ति. अग्रे लिट्लकार प्रत्ययः अस्ति. लिटि परे आम्. So like we have say pat ishya ti. So the lit lakara is there. लकारे परे मध्ये आम् प्रत्ययः कृतः. इदानीं किं क्रियते? आमः इति सूत्रमस्ति. तेन आम् प्रत्ययात् परस्य लकारस्य लुक् भवति. सो आमः. सो लेहे इति अनुवर्तते. So the anuvritti is not shown here. So you can see here lehe. Mantre ghasah varanasha vrida hadvrit kr गमिजनिभ्यो लेहे. लेहे लेहे इत्युक्ते ली इत्यस्य नाम लिट् लकारस्य इत्युच्यते. Okay. So आम् प्रत्ययात् परस्य लिट् लकारस्य लुक् भवति. लुक् इत्युक्ते लोपः. प्रत्ययस्य लुक् श्लु लुपः. So you have एध ल. कास् इजादेश गुरुमतो नृच्छः इत्यनेन आम् प्रत्ययः कृतः. So एधाम् ल. इदानीम् आमः इत्यनेन ल इत्यस्य लोपे एधाम् इति भवति. So the previous thing what we saw will all be there. चोरयाम् चिन्तयाम् एधाम् जुहवाम् बिभयाम्. सर्वत्रापि लकारस्य लोपः भवति. अपरः अत्यन्तं विशिष्टः अंशः इदं कृदन्तम् अस्ति. एधाम् इति कृदन्तं. किमर्थं कृदन्तं? लिट् लकारः. सर्वेपि लकाराः धात्वधिकारे सन्ति. कृदतिङ् अतिङ् प्रत्ययः कृत् भवति. अत्र तिङ् प्रत्ययः न कृतः. Because without the adesha itself, the lakara itself is getting deleted by amaha. So लकारस्यैव तत्र लुक् भवति. प्रत्ययलक्षणेन एधाम् इति कृदन्तम्. कृदन्तम् अस्ति चेत् किम्? कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा भवति. सो एधाम् इस् अ प्रातिपदिक. प्रातिपदिकं चेत् किम्? स्वौजसमोक्षश् इत्यादिना सुप्रत्ययः भवति. अनन्तरम् अव्ययत्वम् अस्ति. कृन्मे जन्तः इति सूत्रम्. अव्ययसंज्ञा भिन्नैः सूत्रैः विधीयते. स्वरादिनिपातम् अव्ययम् तद्धितश्च सर्वविभक्तिः. कृन् मेजन्तः. मेजन्तः कृत् मकारान्तः अथवा एजन्तः कृदन्तः अस्ति चेत्. a कृदन्त शब्द which is makaranta like tumun. Why is kartum an avyaya? Because of this sutra. This sutra says a makaranta krudanta. So tum ityatra makarah asti.
एवं नमुल् प्रत्ययः स्मारं स्मारं दर्शं दर्शं मकारान्तः मकारान्तः कृदन्तः अव्ययसंज्ञकः भवति एवम् अत्रापि एधाम् इति मकारान्तः कृदन्तः अस्य अव्ययसंज्ञा अस्ति अव्ययादाप्सुपः इत्यनेन सुप्रत्ययस्य लोपः भवति It's very, very special. Why we need to do this, we will see when we come to the prakriya. Kintu etad bhavati. So, atra kim jnatam etesham dhatunam litlakare pare am pratyayah bhavati. Ami pare angakaryani bhavanti. Am pratyayat parasya lakarasya luk bhavati. Tasya kridantatvena supratyayah bhavati. अव्यय संज्ञाम् आश्रित्य तस्य लोपः भवति. So we are left with edham, chorayam, etc., which is now technically an avyaya. Okay, clear so far? Prashnaah santi va? Ekah prashnaah, why is it bibhayam and not bibheyam? Bibheyam, we did guna, then echo ayavayavah. Echaha achipare. When ekara is followed by ach, it gets ay as the adesha. So it becomes bibhayam. Is it only sandhi? Yes, as in this step is only sandhi. So bibhi am becoming bibhe am is sarvadhatuka ardhadhatukayoho iti gunaha, which is an angakarya. Then a plus a is aya is just sandhi. Okay. Any other question? So next we have a choice. So, but we don't stop here. We know the forms are edhamasa, edham babhuva, edham chakre. This is first stage. So, in the first stage, am pratyayah kriyate laka angakaryani lakarasya luk. And now we are ready with edham. But even though this is a pada, we cannot use this independently because there is a sutra which says anuprayoga. Immediately after this am, you have to add something. Okay, which is the kribhastinam anuprayogah. Actually, I'm wondering if we should do this now or not, because I mean, if I start, we cannot stop. We have to go the whole this one, but probably it will be too much for today because it's already 9. So we will stop here. So in the next class, we will see what happens in the next step. So there are 2 stages for these 5. The first step is adding am and then deleting the original lit lakara. In the next step, what we do is we add the forms, the lit lakara ready-made forms of 3 dhatus, the bhu, as and kr. So all these 3 dhatus, we prepare the lit lakara form separately. It is added to this am. So you have chorayam, and we already know babhuva, babhuvatuhu, babhuvuhu. All those forms are added to chorayam. So we get chorayam babhuva, chorayam babhuvatuhu, chorayam babhuvuhu, chorayam babhuvitha, chorayam babhuvatuhu, chorayam babhuva, chorayam babhuva, chorayam babhuviva, chorayam babhuvima. It's very, very interesting. This is actually 2 words. Chorayam is one. It is an avyaya and a kridanta. But it cannot be used independently. It has to be compulsorily followed by a lit lakara form. Can be bhu or as or kr. So the bhu dhatu forms we already know. But for as dhatu and kr dhatu, what happens? We have to see. So that we will see in the next class. Okay. So if you have not worked out the forms of lit lakara, which we did last class, please, you have time now. There is the weekend. Please do complete, because if you are familiar with the general thing of lit lakara, this is very easy. It's a breeze actually. It's very similar. There is nothing different. But if you don't know it, this will become overwhelming. So kripaya gatavargasya yad grihakaryam tat saptahante samapayantu. Agrima varge we will complete this. येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते.